सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वयोजना। कालपुरं नाम राज्यं। तस्य राजा कालेश्वरः। तस्मिन् राज्ये कश्चन विशेषनियमः आसीत्। यः राजा भवेत् सः षडेयवर्षाणि राजत्वसुखम् अनुभवेत् इति। षण्णां वर्षाणाम् अनन्तरं सागरोपमस्य सरोवरस्य अपरस्मिन् तीरे स्थिते घोरारण्ये सः परित्यज्यते स्म। तत्र क्रूरमृगाः भवन्ति। तत्र गतः राजा अचिरातेव प्राणान् त्यजति स्म। क्रूरमृगाणाम् आहारतां याति स्म वा। यः राजपदवीं प्राप्नुयात् सः 3 वर्षाणि हर्षेण जीवति स्म। 6 वर्षस्य समाप्तिकाले तु सः नितरां खिन्नमनस्कः भवति स्म। राज्यात् निर्गमनावसरे सः बहुधा आक्रन्दति स्म, विलपति स्म च। एवं राज्याच्युतं कश्चित् राजानम् अरण्यं प्रापयितुम् उद्यतः अभवत् नाविकः। प्रयाणावसरे तेन महत् आश्चर्यं प्राप्तं। यतः अयं राजा अरण्यं प्रति गमनसमये अपि हसन्मुखः एव आसीत्, न विषादः विलपनं वा। नाविकः राजानं सरोवरस्य अपरं तीरं प्रापयत्। राजा तु नाविकम् उद्दिश्य शुभम् आशास्य उत्साहेन एव अरण्यदिशिं पदानि अस्थापयत्। एतस्य दर्शनात् नाविकेन महत् आश्चर्यं प्राप्तं। सः कुतूहलेन राजानम् अन्वसरत्। किञ्चित् दूरं यदा गतं तदा कश्चन राजमार्गः, मार्गम् उभयतः गृहाणि, मार्गे जनाः, रमणीयम् उद्यानं, भव्यः प्रसादः इत्यादयः तेन दृष्टाः। राजानं स्वागतीकर्तुं प्रासादस्य पुरतः बहवः उपस्थिताः आसन्। यस्मिन् अरण्ये क्रूराः जन्तवः वसन्ति इति जनश्रुतिः, तत्र कथम् अस्य प्रासादोद्यानगृहादीनां सद्भवः इति तेन नाविकेन न ज्ञातम्। स्वस्य कुतूहलं रोद्धुम् अशक्नुवन् सः अग्रे गत्वा राजानं प्रणम्य, महाराज, कथम् एतत् सर्वं सम्पन्नम् इति अपृच्छत्। तदा राजा स्मेरमुखः सन् अवदत्, यस्मिन् दिने सिंहासनारोहणं कृतं तस्मिन्नेव दिने अस्य अरण्यप्रदेशस्य अभिवृद्ध्यर्थं मया अवधानं दत्तम्। आदौ विशाला भूमिः कृषियोग्या कृता। ततः कृष्यर्थं जनाः नियुक्ताः। ते अत्रैव वसन्तः कृषिम् अकुर्वन्। वर्षद्वयाभ्यन्तरे अत्र विशालः ग्रामः निर्मितः। ततः मया मार्गाः परिकल्पिताः। उद्यानभवनप्रासादप्रभृत्यः अपि निर्मिताः। एवं मम निवृत्तिकाले अत्र एकं समृद्धं नगरं निर्मितम् अभवत्। अतः निवृत्तिजीवनं कथं यापनीयम् इत्यत्र मयि कापि चिन्ता न उत्पन्ना एव। यः भाविजीवनविषये समुचितां पूर्वयोजनां कुर्यात् सः कदापि सन्तप्तः न भवेत् इत्येतत् ज्ञापितुमेव मया एवम् अनुष्ठितम्। अत्र मम मनः विशेषतः रमते इति न। अत्र अल्पकालं स्थित्वा अग्रे अहं वानप्रस्थाश्रमी भवेयमेव इति।